ಶ್ರೀ ದಕ್ಷಿಣಾಮೂರ್ತಿ ಸಹಸ್ರನಾಮ ಸ್ತೋತ್ರಂ ಅಶ್ಯ ಶ್ರೀ ದಕ್ಷಿಣಾಮೂರ್ತಿ ಸಹಸ್ರನಾಮ ಸ್ತೋತ್ರ ಮಹಾಮಂತ್ರಸ್ಯ ಬ್ರಹ್ಮಾ ಋಷಿಃ ಗಾಯತ್ರೀ ಛಂದಃ ದಕ್ಷಿಣಾಮೂರ್ತಿರ್ದೇವತಾ ಓಂ ಬೀಜಂ ಸ್ವಾಹಾ ಶಕ್ತಿಃ ನಮಃ ಕೀಲಕಂ ಮೇಧಾ ದಕ್ಷಿಣಾಮೂರ್ತಿ ಪ್ರಸಾದ ಸಿದ್ಧ್ಯರ್ಥೇ ಜಪೇ ವಿನಿಯೋಗಃ ಭಸ್ಮವ್ಯಾಪಾಂಡುರಾಂಗಶಶಿಶಕಲಧರೋ ಜ್ಞಾನಮುದ್ರಾಕ್ಷಮಾಲಾ ವೀಣಾಪುಸ್ತೈರ್ವಿರಾಜತ್ವರಕಮಲಧರೋ ಯೋಗಪಟ್ಟಾಭಿರಾಮಃ ವ್ಯಾಖ್ಯಾಪೀಠೇ ನಿಷಣ್ಢೋ ಮುನಿವರಣಿಕರೈಃ ಸೇವ್ಯಮಾನಃ ಪ್ರಸನ್ನಃ ಸವ್ಯಾಳಃ ಕೃತ್ತಿವಾಸಾಃ ಸತತಮವದುನೋ ದಕ್ಷಿಣಾಮೂರ್ತಿರೀಶಃ ಓಂ ಸಿದ್ಧಿತೋಯ ನಿಧೇರ್ಮಧ್ಯೆ ರತ್ನಗ್ರೈವೇ ಮನೋರಮೇ ಕದಂಬವಣಿಕಾ ಮಧ್ಯೆ ಶ್ರೀಮದ್ವಟತರೋ ರಥಃ ಆಸೀನಮಾದ್ಯಂ ಪುರುಷಂ ಆದಿಮಧ್ಯಾಂತವರ್ಜಿತಂ ಶುದ್ಧಸ್ಫಟಿಕ ಗೋಕ್ಷೀರ ಶರತ್ಪೂರ್ಣೇಂದು ಸನ್ನಿಭಂ ದಕ್ಷಿಣೇ ಚಾಕ್ಷಮಾಲಾಂ ಚ ವನ್ನಿಂ ವೈವಾಮಹಸ್ತಕೇ ಜಟಾಮಂಡಲ ಸಂಲಗ್ನ ಶೀತಾಂ ಶುಕರಮಂಡಿತಂ ನಾಗಹಾರದರಂ ಜಾರು ಕಂಕಣೈಃ ಕಟಿಸೂತ್ರಕೈಃ ವಿರಾಜಮಾನ ವೃಷಭಂ ವ್ಯಾಘ್ರಚರ್ಮಾಂಬರಾವೃತಂ ಚಿಂತಾಮಣಿಮಹಾಬೃಂದೈಃ ಕಲ್ಪಕೈಃ ಕಾಮಧೇನುಭಿಃ ಚತುಷ್ಷಷ್ಟಿಕಲಾ ವಿದ್ಯಾ ಮೂರ್ತಿಭಿಃ ಶ್ರುತಿಮಸ್ತಕೈಃ ರತ್ನಸಿಂಹಾಸನೇ ಸಾಧು ದ್ವೀಪಿ ಚರ್ಮ ಸಮಾಯುತೇ ತತ್ರಾಷ್ಟದಳ ಪದ್ಮಸ್ಯ ಕರ್ಣಿಕಾಯಾಂ ಶುಶೋಭನೇ ವೀರಾಸನೆ ಸಮಾಸೀನಂ ಲಂಬದಕ್ಷಪದಾಂಬುಜಂ ಜ್ಞಾನಮುದ್ರಾಂ ಪುಸ್ತಕಂ ವಾ ವರಭೀತಿಕರಂ ಹರಂ ಪಾದಮೂಲ ಸಮಾಕ್ರಾಂತ ಮಹಾಭಸ್ಮಾರ ವೈಭವಂ ರುದ್ರಾಕ್ಷಮಾಲಾಭರಣಭೂಷಿತಂ ಭೂತಿಭಾಸುರಂ ಗಜಚರ್ಮೋತ್ತರೀಯಂ ಚ ಮಂದಸ್ಮಿತಮುಖಾಂಬುಜಂ ಸಿದ್ಧಬೃಂದೈರ್ಯೋಗಿಬೃಂದೈರ್ಮುನಿಬೃಂದೈರ್ನಿಷೇವಿತಂ ಆರಾಧ್ಯಮಾನ ವೃಷಭಂ ಅಗ್ನೀಂದುರವಿಲೋಚನಂ ಪೂರಯಂತಂ ಕೃಪಾ ದೃಷ್ಟ್ಯಾ ಪುಮರ್ತಾನಾಶ್ರಿತೇ ಜನೇ ಏವಂ ವಿಭಾವಯೇಧೀಶಂ ಸರ್ವವಿದ್ಯಾಕಲಾನಿಧಿಂ ಓಂ ದೇವದೇವೋ ಮಹಾದೇವೋ ದೇವಾನಾಮಪಿ ದೇಶಿಕಃ ದಕ್ಷಿಣಾಮೂರ್ತಿರೀಶಾನೋ ದಯಾಪೂರಿತ ದಿಂಮುಖಃ ಕೈಲಾಸ ಶಿಖರೋತ್ತುಂಗಕಮನೀಯ ನಿಜಾಕೃತಿಃ ವಟದ್ರುಮತಟೀ ದಿವ್ಯ ಕನಕಾಸನ ಸಂಸ್ಥಿತಃ ಕಟೀತಟಪಟೀಭೂತ ಕರಿಚರ್ಮೋಜ್ವಲಾಕೃತಿಃ ಪಾಟೀರಪಾಂಡುರಾಕಾರ ಪರಿಪೂರ್ಣ ಸುಧಾಧಿಪಃ ಜಟಾಕೋಟೀರ ಘಟಿತ ಸುಧಾಕರ ಸುಧಾಪ್ಲುತಃ ಪಶ್ಯಲ್ಲಲಾಟ ಸುಭಗ ಸುಂದರ ಭ್ರೂವಿಲಾಸವಾನ್ ಕಟಾಕ್ಷಸರಣೀ ನಿರ್ಯತ್ ಕರುಣಾಪೂರ್ಣಲೋಚನಃ ಕರ್ಣಾಲೋಲತಟಿದ್ವರ್ಣ ಕುಂಡಲೋಜ್ವಲಕಂಠಭೂಃ ತಿಲಪ್ರಸೂಣ ಸಂಕಾಶ ನಾಸಿಕಾತಟಭಾಸುರಃ ಮಂದಸ್ಮಿತಸ್ಫುರನ್ಮುಗ್ಧ ಮಹನೀಯ ಮುಖಾಂಬುಜಃ ಕುಂದಕುಡ್ಮಲ ಸಂಸ್ಪರ್ಧಿ ದಂತಪಂಕ್ತಿವಿರಾಜಿತಃ ಸಿಂಧೂರಾರುಣ ಸುಸ್ನಿಗ್ಧ ಕೋಮಲಾಧರ ಪಲ್ಲವಃ ಶಂಕಾಟೋಪಕಲ ದಿವ್ಯ ಕಳವೈಭವ ಮಂಜುಳಃ ಕರಗಂಧಲಿತ ಜ್ಞಾನ ಮುದ್ರಾ ರುದ್ರಾಕ್ಷ ಮಾಲಿಕಃ ಅನ್ಯಹಸ್ತದಲನ್ಯಸ್ತ ವೀನಾ ಪುಸ್ತೋಲ್ಲಸದ್ವಪುಃ ವಿಶಾಲ ರುಚಿರೋರಸ್ಕ ಬಲಿಮತ್ಪಲ್ಲವೋಧರಃ ಬೃಹತ್ಕಟಿಲಿತಂಬಾಡ್ಯಃ ಪೀವರೋರುದ್ವಯಾನ್ವಿತಃ ಜಂಘಾವಿಜಿತೋಣೀರಸ್ತುಂಗಕುಲ್ಪಯುಗೋಜ್ವಲಃ ಮೃದುಪಾಟಲಪಾದಾಬ್ಜ ಚಂದ್ರಾಭನಕದೀಧಿಃ ಅಪಸವ್ಯೋರುವಿನ್ಯಸ್ತ ಸವ್ಯಪಾದಸರೋರುಹಃ ಘೋರಾಪಸ್ಮಾರ ನಿಕ್ಷಿಪ್ತ ಧೀರದಕ್ಷಪದಾಂಬುಜಃ
सनकादिमुनिध्येये सर्वाभरणभूषितः दिव्यचन्दनलिप्ताङ्गश्चारुहासपरिष्कृतः कर्पूरधवलाकारः कन्दर्पशतसुन्दरः कात्यायनी प्रेमनिधिः करुणारसवारिधिः कामिदार्थः प्रभः श्रीमत्कमलावल्लभप्रियः कटाक्षितात्मविज्ञानः कैवल्यानन्दकन्दलः मन्दहाससमानेन्दुश्चिन्नाज्ञानतमस्थितिः संसारानलसन्तप्तजनतामृतसागरः गम्भीरहृदयाम्बोजनभोमणिनिभाकृतिः निशाकरकराकारवशीकृतजगत्त्रयः तापसाराध्यपादाब्जतरुणानन्दविग्रहः भूतिभूषितसर्वाङ्गो भूताधिपतिरीश्वरः वदनेन्दुस्मितज्योत्स्नानिलीनत्रिपुराकृतिः तापत्रयतमो बाणुः पापारण्यदवानलः संसारसागरोद्धर्ता हंसार्ग्योपास्य विग्रहः ललाटहुलमुद्दग्धमनोभवशुभाकृतिः दुश्चीकृतजगज्जालस्तुषारकरशीतलः अस्तङ्गदसमस्तेच्यो निस्तुलानन्दमन्दरः धीरोदात्तगुणादार उदारवरवैभवः अपारकरुणामूर्तिरज्ञानध्वान्तभास्करः भक्तमानसहंसार्ध्यो भवामयभिषक्तमः योगीन्द्रपूज्यपादाब्जो योगपट्ठोल्लसत्कटिः शुद्धस्फटिकसङ्काशो भक्तपन्नकभूषणः नानामुनिसमागीर्णो नासाग्रण्यस्तलोचनः वेदमूर्तैकसंवेद्यो नादध्यानपरायणः धराधरेन्दुरानन्दसन्दोहरससागरः द्वैतबृन्दविमोहान्त्यपराकृतदृगद्बुधः प्रत्यगात्मा परम् ज्योतिः पुराणः परमेश्वरः प्रपञ्चोपशमः प्राज्ञः पुण्यकीर्तिः पुरातनः सर्वाधिष्ठानसन्मात्र स्वात्मबन्धहरोहरः सर्वप्रेमनिजाहासः सर्वानुग्रहकृच्छिवः सर्वेन्द्रियगुणाभासः सर्वभूतगुणाश्रयः सच्चिदानन्दपूर्णात्मा स्वेमहिम्नि प्रतिष्ठितः सर्वभूतान्तरः साक्षी सर्वज्ञः सर्वगामदः सनकादिमहायोगी समाराधितपादुकः आदिदेवोदया सिन्धुः शिक्षितासुरविग्रहः यक्षकिन्नरगन्धर्वस्तूयमानात्मवैभवः ब्रह्मादिदेवविनुतो योगमायानियोजकः शिवयोगी शिवानन्दः शिवभक्तसमुद्धरः वेदान्तसारसन्दोहः सर्वसत्त्वावलम्बनः वटमूलाश्रयो वाग्मी मान्यो मलयजप्रियः सुशीलो वाञ्छितार्थज्ञः प्रसन्नवदने क्षण नृत्तगीतकलाविज्ञः कर्म वित्कर्ममोचकः कर्मसाक्षी कर्ममयः कर्मणाम् च फलप्रदः ज्ञानदाता सदाचारः सर्वो भद्रवमोचकः अनाथनाथो भगवानाश्रितामरपादपः वरःप्रदः प्रकाशात्मा सर्वभूतहिते रतः व्याघ्रचर्मासनासीन आदिकर्ता महेश्वरः सुविक्रमः सर्वगतो विशिष्टजनवत्सलः चिन्ताशोकप्रशमनो जगदानन्दकारकः रश्मिमान् भुवनेशश्च देवासुरसुपूजितः मृत्युञ्जयो व्योमकेशः शत्रिंशत्तत्त्वसङ्ग्रहः अज्ञातसम्भवो भिक्षुः अद्वितीयो दिगम्बरः समस्तदेवतामूर्तिः सोमसूर्याग्निलोचनः सर्वसाम्राज्यनिपुणो धर्ममार्गप्रवर्तकः विश्वाधिकः पशुपतिः पशुपाशविमोचकः अष्टमूर्तिर्देप्तमूर्तिर्नामोच्चारणमुक्तिदः सहस्रादित्यसङ्काशः सदा षोडशवार्षिकः दिव्यकेलीसमायुक्तो दिव्यमाल्याम्बरावृतः अनर्घरत्नसम्पूर्णो मल्लिकाकुसुमप्रियः तप्तचामीकराकारो जितदावानलाकृतिः निरञ्जनो निर्विकारो निजावासो निराकृतिः जगद्गुरुर्जगत्कर्ता जगदीशो जगत्पतिः कामहन्ता काममूर्तिः कल्याणवृषवाहनः गङ्गाधरो महादेवो दीनबन्धविमोचकः धूर्जटिः कण्डपरशुः सद्गुणो गिरिजासकः अव्ययो भूतसेनेशः पापघ्नः पुण्यदायकः
उपदेष्टा दृढप्रज्ञो रुद्रो रोगविनाशनः नित्यानन्दो निराधारो हरो देवशिखामणिः प्रणतार्तिहरः सोमः सान्द्रानन्दो महामतिः आश्चर्यवैभवो देवः संसारार्णवतारकः यज्ञेशो राजराजेशो भस्मरुद्राक्षलाञ्छनः अनन्तस्तारकस्तानुः सर्वविद्येश्वरो हरिः विश्वरूपो विरूपाक्षः प्रभुः परिभृडो दृढः भव्योजितारिषड्वर्गो महोदारो विशासनः सुकीर्तिराधिपुरुषो जरामरणवर्जितः प्रमाणभूतो दुर्ज्ञेयः पुण्यः परपुरञ्जयः गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः सुखदत्कारणम् कर्ता भवबन्धविमोचकः अनिर्विण्णो गुणग्राही निष्कलङ्कः कलङ्कः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः चराचरात्मा सूक्ष्मात्मा विश्वकर्मा तमोपहृते भुजङ्गभूषणोपर्गस्तरुणः करुणालयः अणिमादिगुणोपेतो लोकपश्यविदायकः योगपट्ठधरो मुक्तो मुक्तानाम् परमागतिः गुरुरूपधरः श्रीमत्परमानन्दसागरः सहस्रबाहुः सर्वेशः सहस्रावयवान्वितः सहस्रमूर्धा सर्वात्मा सहस्राक्षः सहस्रपात् निराभासः सूक्ष्मतनुर्हृदि ज्ञातः परात्परः सर्वात्मकः सर्वसाक्षी निःसृङ्गो निरुपद्रवः निष्कलः सकलाध्यक्षश्चिन्मयस्तमसः परः ज्ञानवैराग्यसम्पन्नो योगानन्दमयः शिवः शाश्वतैश्वर्यसम्पूर्णो महायोगीश्वरेश्वरः सहस्रशक्तिसंयुक्तः पुण्यकायो दुरासतः तारकब्रह्मसम्पूर्णस्तपस्विजनसंवृतः वितीन्द्रामरसम्पूज्य ज्योतिषाम् ज्योतिरुत्तमः निरक्षरो निरालम्ब स्वात्मा रामो विकर्तनः निरवद्यो निरातङ्गो भीमो भीमपराक्रमः वीरभद्रः पुरारातिर्जलन्धरशिरोहरः अन्धकासुरसंहर्ता भगनेत्रभितद्बुधः विश्वग्रासो धर्मशत्रुर्ब्रह्मज्ञानैकमन्दरः अग्रेसरस्तीर्थभूतश्चितपस्मावकुण्ठनः अकुण्ठमेधा श्रीकण्ठो वैकुण्ठपरमप्रियः ललाटोज्ज्वलनेत्राब्जस्तुषारकरशेखरः गजासुरशिरच्छेत्ता गङ्गोद्भासितमूर्धजः कल्याणाचलकोदण्डः कमलापतिसायकः वारांशेवधितूणीरः सरोजासनसारथिः त्रयीतुरङ्गसङ्क्रान्तो वासुकिज्याविराजितः रवीन्दुचरणाचारी धरारथविराजितः त्रय्यन्दप्रग्रहोदार चारुखण्डारवोज्ज्वलः उत्तानपर्वलोमाढ्यो लीलाविजितमन्मथः जातुप्रपन्नजनता जीवनोपायनोत्सुकः संसारार्णवनिर्मग्नसमुत्तरणपण्डितः मतद्विरतधिक्कारी गतिमञ्जुलवैभवः मत्तकोकिलमाधुर्यरसनिर्भरगीर्गणः कैवल्योदधिकल्लोललीलाताण्डवपण्डितः विष्णुर्जिष्णुर्वासुदेवः प्रभविष्णुः पुरातनः वर्धिष्णुर्वरदो वैद्यो हरिर्नारायणोच्युतः अज्ञानवनदावाग्निः प्रज्ञाप्रासादभूपतिः सर्पभूषितसर्वाङ्गः कर्पूरोज्ज्वलिताकृतिः अनादिमद्यनिधनो गिरीशो गिरिजापतिः वीररागो विनीतात्मा तपस्वी भूतपावनः देवासुरगुरुध्येयो देवासुरनमस्कृतिः देवाधिदेवो देवर्षिर्देवासुरवरप्रदः सर्वदेवमयोचिन्त्यो देवात्मा चात्मसम्भवः निर्लेभो निष्प्रपञ्चात्मा निर्विघ्नो विघ्ननाशकः एकज्योतिर्निरातङ्गो व्याप्तमूर्तिरणाकुलः निरमद्यपदोपाधिर्विद्याराशिरनुत्तमः नित्यानन्दस्सुराध्यक्षो निःसङ्कल्पो निरञ्जनः निष्कलङ्को निराकारो निष्प्रपञ्चो निरामयः विद्याधरो वियत्केशो मार्कण्डेयवरप्रदः भैरवो भैरवीनाथः कामदः कमलासनः वेदवेद्यः सुरानन्दो लसज्ज्योतिः प्रभाकरः चूडामणिः सुराधीशो यज्ञकेशो हरिप्रियः
నిర్లేపోనీతి మాన్ సూత్రీ శ్రీహాలాహలసుందర ధర్మదక్షో మహారాజ కిరీటీ వందితో గుహ మాధవో యామినీ నాథ శంబర శబరీ ప్రియ సంగీతవేత్తలోకజ్ఞ శాంతః కలశ సంభవః బ్రహ్మణ్యో వరదో నిత్యశూలీ గురువరోహరః మార్తాండః పుండరీకాక్షో లోకనాయక విక్రమః ముకుందార్చ్యో వైద్యనాథః పురందరవరప్రదః భాషావిహీనో భాషజ్ఞో విఘ్నేశో విఘ్ననాశనః కిన్నరేశో బృగద్వాణు శ్రీనివాసః కపాలభృత్ బిల్వో భూతభావజ్ఞో భీమసేనో దివాకరః విశ్వప్రియో వశిష్ఠేశః సర్వమార్గః ప్రవర్తకః ఓషధీశో వామదేవో గోవిందో నీలలోహితః షడర్దనయనః శ్రీమన్ మహాదేవో వృషధ్వజః కర్పూరదీపికాలోలః కర్పూరరసచర్చితః అవ్యాజకరుణామూర్తిస్త్యాగరాజః క్షపాకరః ఆశ్చర్యవిగ్రహ సూక్ష్మః సిద్ధేశః స్వర్ణభైరవః దేవరాజః కృపాసింధురద్వయో హితవిక్రమః నిర్భేదో నిత్యసత్త్వస్థో నిర్యోగక్షేమ ఆత్మవాన్ నిరపాయో నిరాసంగో నిశ్శబ్దో నిరుపాధికః భవః సర్వేశ్వరస్వామీ భవభీతి విభంజనః దారిద్ర్యస్తృణకూటాగ్నిస్దారితాసురసంతతిః ముక్తిదో ముదితో గుబ్జో ధార్మికో భక్తవత్సలః అభ్యాసాదిశయజ్ఞేయశ్చంద్రమౌళిః కళాధరః మహాబలో మహావీర్యో విభుశ్రీశశుభప్రదః సిద్ధః పురాణపురుషో రణమండలభైరవః సద్యో జాతో వటారణ్యవాసీ పురుషవల్లభః హరికేశో మహాత్రాత నీలగ్రీవః సుమంగళః హిరణ్యబాహుస్తీక్ష్ణాంశుః కామేశ సోమ విగ్రహః సర్వాత్మా సర్వకర్తా చ తాండవో ముండమాలికః అగ్రగణ్యస్సు గంభీరో దేశికో వైదికోత్తమః ప్రసన్నదేవో వాగీశశ్చింతాతిమిరభాస్కరః గౌరీపతిస్తుంగమౌళిర్మఖరాజో మహాకవిః శ్రీధరః సర్వసిద్ధేశో విశ్వనాథో దయానిధిః అంతర్ముఖో బహిర్దృష్టిః సిద్ధవేషమనోహరః కృత్తివాసాః కృపాసింధుర్మంత్రసిద్ధో మతిప్రదః మహోత్కృష్టః పుణ్యకరో జగత్సాక్షీ సదాశివః మహాక్రతుర్మహాయజ్వా విశ్వకర్మా తపోనిధిః ఛందోమయో మహాజ్ఞానీ సర్వజ్ఞో దేవవందితః సార్వభౌమః సదానందః కరుణామృతవారిధిః కాలకాలః కలిధ్వంసీ జరామరణనాశకః శ్రీకంఠశ్చిదానందో యోగినీ గణసేవితః చండీశస్సుక సంవేద్యః పుణ్యశ్లోకో దివస్పతిః స్థాయీ సకలతత్వాత్మా సదాసేవకవర్ధనః రోహితాశ్వః క్షమారూపీ తప్తచామీకరప్రభః త్ర్యంబకేశో వరరుచిర్దేవదేవశ్చతుర్భుజః విశ్వంబరో విచిత్రాంగో విధాతా పురశాసనః సుబ్రహ్మణ్యో జగత్స్వామీ రోహితాక్షః శివోత్తమః నక్షత్రమాలాభరణో మఘవాన్ అఘనాశనః విధికర్తా విధానజ్ఞః ప్రధానపురుషేశ్వరః చింతామణిః సురగురుర్ధ్యేయో నీరాజనప్రియః గోవిందో రాజరాజేశో బహుపుష్పార్చనప్రియః సర్వానందోదయారూపీ శైలజాసు మనోహరః సువిక్రమః సర్వగతో హేతుసాధనవర్జితః వృషాంగోరమణీయాంగః సదంగ్రిః సామపారగః మంత్రాత్మా కోటికంతర్ప సౌందర్యరసవారిధిః యజ్ఞేశో యజ్ఞపురుషః సృష్టిస్థిత్యంతకారణం పరహంసైకజిజ్ఞాస్య స్వప్రకాశస్వరూపవాన్ మునిమృగ్యో దేవమృగ్యో మృగహస్తో మృగేశ్వరః మృగేంద్రచర్మవసనో నరసింహనిపాతనః మునివంద్యో మునిశ్రేష్టో మునివృందనిషేవితః దుష్టమృత్యురదుష్టేహో మృత్యుః మృత్యుపూజితః అవ్యక్తోంబుజజన్మాదికోటికోటిసుపూజితః లింగమూర్తిరలింగాత్మా లింగాత్మా లింగవిగ్రహః యజుర్మూర్తిః సామమూర్తిర్రంగమూర్తిర్మూర్తివర్జితః విశ్వేశో గజచర్మైకచేలాంచితకటీతటః పావనాంద్రేవ సద్యోగీ జనసార్థసుధాకరః అనందసోమసూర్యాగ్నిమండలప్రతిమప్రభః చింతాశోకప్రశమనః సర్వవిద్యావిశారదః
भक्तविज्ञप्ति सन्धाता कर्ता गिरिवराकृतिः ज्ञानप्रदो मनोवासः क्षेम्यो मोहविनाशनः सुरोत्तमश्चित्रवाणुः सदा वैभवतत्परः सुहृदग्रेसरसिद्धज्ञानमुद्रोगणाधिपः आगमश्चर्म वसनो वाञ्छितार्थफलप्रदः अन्तर्हितो समानश्च देवसिंहासनाधिपः विवादहन्ता सर्वात्मा कालः कालविवर्जितः विश्वाधीतो विश्वकर्ता विश्वेशो विश्वकारणम् योगिध्येयो योगनिष्ठो योगात्मा योगवित्तमः ओङ्काररूपो भगवान् बिन्दुनादमयः शिवः चतुर्मुखादिसंस्तुत्यश्चतुर्वर्गफलप्रदः सत्याजलगुहावासः साक्षान्मोक्षरसामृतः दक्षाद्वरसमुच्छेत्ता पक्षपादविवर्जितः ओङ्कारवाचकः शम्भुः शङ्करशशिशीतलः पङ्कजासनसंसेव्यः किङ्करामरवत्सलः न दुर्भाग्यतूलाग्निः कृतकौतुकमङ्गलः त्रिलोकमोहनः श्रीमत्त्रिपुण्ड्राङ्गितमस्तकः प्रौञ्चारिजनकः श्रीमद्गणनाथसुतान्वितः अद्भुतानन्दवरदो परिच्छिन्नात्मवैभवः इष्टापूर्तप्रियः सर्व एकवीरः प्रियं वदः ऊहाबोहविनिर्मुक्त ओङ्कारेश्वरपूजितः रुद्राक्षवक्षा रुद्राक्षरूपो रुद्राक्षपक्षकः भुजगेन्द्रसत्कण्ठो भुजङ्गाभरणप्रियः कल्याणरूपः कल्याणः कल्याणगुणसंशयः सुन्दरभ्रूः सुनयनः सुललाटः सुकन्धरः विद्वज्जनाश्रयो विद्वज्जनस्तव्यपराक्रमः विनीतवत्सलो नीतिस्वरूपो नीतिसंश्रयः अतिरागी वीररागी रागहेतुर्विरागवित् रागः रागशमनो रागदो रागिरागवित् मनोन्मनो मनोरूपो बलप्रमथनो बलः विद्याकरो महाविद्यो विद्या विद्याविशारदः वसन्तकृद्वसन्तात्मा वसन्तेशो वसन्ततः प्रावृत्कृत्प्रावृडाकारः प्रावृत्कालः प्रवर्तकः शरन्नाथः शरत्कालनाशकः शरदाश्रयः कुन्दमन्दारपुष्पौघलसद्वायुनिषेवितः दिव्यदेहप्रभाकूटसन्दीपितदिगन्धरः देवासुरगुरुस्तव्यो देवासुरनमस्कृतः वामाङ्गभागविलसच्छ्यामलावीक्षणप्रियः कीर्त्याधारः कीर्तिकरः कीर्तिहेतुरहेतुकः शरणागतदीनार्चिपरित्राणपरायणः महाप्रेतासनासीनो जितसर्वपितामहः मुग्धाधामपरीताङ्गो नानागानविशारदः विष्णुब्रह्मादिवन्द्याङ्ग्रिर्नानादेशैकनायकः धीरोधात्तो महाधीरो धैर्यदो धैर्यवर्धकः विज्ञानमय आनन्दमयः प्राणमयोन्नदः भवाब्धितरणोपायः कविर्दुःस्वप्ननाशनः गौरीविलाससदनः पिशाचानुसरावृतः दक्षिणाप्रेमसन्तुष्टो दारिद्र्यबडवानलः अद्भुतानन्दसङ्ग्रामो डक्कावादनतत्परः प्राच्यात्मा दक्षिणाकारः प्रतीच्यात्मोत्तराकृतिः ऊर्ध्वाद्यन्यदिगाकारो मर्मज्ञः सर्वशिक्षकः युगावहो युगादीशो युगात्मा युगनायकः जङ्गमस्थावराकारः कैलाशशिखरप्रियः हस्तराजत्पुण्डरीकः पुण्डरीकनिभेक्षणः लीलाविडम्बिदवपुर्भक्तमानसमण्डितः बृन्दारकप्रियतमो बृन्दारकपरार्चितः नानाविधानेकरत्नरसत्कुण्डलमण्डितः निःसीममहिमानित्यलीलाविग्रहरूपधृते चन्दनद्रवदिक्ताङ्गश्चाम्बेयकुसुमार्चितः समस्तभक्तसुगदः परमाणुर्महाक्रदः अलौकिको दुष्प्रदर्शः कपिलः कालकन्दरः कर्पूरगौरः कुशलः सत्यसन्दोजितेन्द्रियः शाश्वतैश्वर्यविभवः पोषकः सुसमाहितः महर्षिनादितो ब्रह्मयोनिः सर्वोत्तमोत्तमः भूमिवारार्तिसंहर्ता षडोर्मिरहितो मृडः त्रिविष्टवेश्वरः सर्वहृदयाम्बुजमध्यगः सहस्रदलपद्मस्तः सर्ववर्णोभशोभितः पुण्यमूर्तिः पुण्यलभ्यः पुण्यश्रवणकीर्तनः
सूर्यमण्डलमध्यस्तश्चन्द्रमण्डलमध्यगः सद्भक्तध्याननिगलशरणागतपालकः श्वेतातपत्ररुचिरश्वेतचामरवीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः आमोदोमोदजनकः सर्पराजोत्तरीयकः कपाली गोविदः सिद्धकान्तिसंवलिताननः सर्वसद्गुरुसंसेव्यो दिव्यचन्दनचर्चितः विलासिनीकृतोल्लास इच्छाशक्तिनिषेवितः अनन्तानन्दसुखदो नन्दनश्रीनिकेतनः अमृताब्धिकृतावासो नित्यक्लीभो निरामयः अनपायोऽनन्तदृष्टिरप्रमेयोजरोमरः तमोमोहप्रतिहतिरप्रदर्ग्यो मृदोऽक्षरः अमोघबुद्धिराधार आधाराधेयवर्जितः ईशनात्रय निर्मुक्त इहामुत्र विवर्जितः ऋग्यजस्सामनयन बुद्धिसिद्धिसमृद्धितः औदार्यनिधिरापूर्ण ऐहिकामुष्मिकप्रदः शुद्धसंवात्रसंविद्धि स्वरूपसुखविग्रहः दर्शनप्रदमाभासो दृष्टिदृश्यविवर्जितः अग्रगण्योचिन्त्यरूपः कलिकल्मषनाशनः विमर्शरूपो विमलो नित्यरूपो निराश्रयः नित्यशुद्धो नित्यबुद्धो नित्यमुक्तो पराकृतः मैत्र्यादिवासनालभ्यो महाप्रलयसंस्थितः महाकैलासनिलयः प्रज्ञानघनविग्रहः श्रीमान् व्याघ्रपुरावासो भुक्तिमुक्तिप्रदायकः जगद्यो निर्जगः साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो दिव्यासिंहासनप्रभुः तत्त्वानाम् प्रकृतिस्तत्त्वम् तत्त्वम् पदनिरूपितः दिक्कालाद्यनवच्छिन्नः सहजानन्दसागरः प्रकृतिः प्राकृताधीतो विज्ञानैकरसाकृतिः निःशङ्गमतिदूरस्तश्चैत्यचेतनचिन्तनः तारकाणाम् हृदन्तस्तस्तारकस्तारकान्तकः ध्यानैकप्रकटो ध्येयो ध्यानी ध्यानविभूषणः परम् व्योम परम् धाम परमात्मा परम् पदम् पूर्णानन्दसदानन्दो नादमद्यप्रतिष्ठितः भ्रमाविपर्ययादीतः प्रणताज्ञाननाशकः बाणार्चिताङ्ग्रिर्बहुतो बालकेलिकुतूहली ब्रह्मरूपी ब्रह्मपदम् ब्रह्मविद्ब्राह्मणप्रियः ब्रूक्षेपदत्तलक्ष्मीगो ब्रूमद्यध्यानलक्षितः यशस्वरो रत्नगर्भो महाराज्यसुखप्रदः शब्दब्रह्माशमप्राप्यो लाभकृल्लोलविश्रुतः शास्ता शिवाद्रिनिलयः शरण्यो याजकप्रियः संसारवैद्यः सर्वज्ञः सभेषज विभेषजः मनोवचोभिरग्रार्ह्यः पञ्चकोशविलक्षणः अवस्थात्रयनिर्मुक्तस्त्ववस्था साक्षितुर्यकः पञ्चभूतादिदूरस्थः प्रत्यगेकरसोऽव्ययः षट्चक्रान्तर्गतोल्लासी षड्विकारविवर्जितः विज्ञानघनसम्पूर्णो वीणावादनतत्परः नीहाराकारगौराङ्गो महालावण्यवारिधिः पराभिचारशमनश्शटद्वोपरिसंस्थितः सुषुम्नामार्गसञ्चारी विसदन्तुनिभाकृतिः